अथ सुब्रह्मण्यष्टोत्तरशतनामस्तोत्रम्। ध्यानं शक्तिहस्तं विरूपाक्षं शिखिवाहं षडाननं दारुणं रिपुरोगग्नं भावये कुकुटध्वजम्। अथ स्तोत्रम्। स्कन्दो गुहः षण्मुखश्च फालनेत्रसुतः प्रभुः पिङ्गलः कृत्तिकासूनुशिखिवाहो द्विषड्भुजः द्विषण्नेत्रः शक्तिधरः पिशिताशप्रभञ्जनः तारकासुरसंहारी रक्षो बलविमर्दनः मत्तः प्रमत्थ उन्मत्तः सुरसैन्यसुरक्षकः देवसेनापतिः प्राज्ञः कृपालोद्भक्तवत्सलः उमासुतः शक्तिधरः कुमारः क्रौञ्चधारणः सेनानीरग्निजन्मा च विशाखः शङ्करात्मजः शिवस्वामी गणस्वामी सर्वस्वामी सनातनः अनन्तमूर्तिरक्षोभ्यः पार्वती प्रियनन्दनः गङ्गासुतः शरोद्भूत आहुतः पावकात्मजः जृम्भः प्रजृम्भ उज्जृम्भः कमलासनसंस्तुतः एकवर्णो द्विवर्णश्च त्रिवर्णः सुमनोहरः चतुर्वर्णः पञ्चवर्णः प्रजापतिरहस्पतिः अग्निगर्भः शमीगर्भो विश्वरेता सुरारिः हरिद्वर्णः शुभकरो पटुश्च वटुवेषभृत् पूजागभस्तिर्गहनश्चन्द्रवर्णः कलाधरः मायाधरो महामायी कैवल्यः शङ्करात्मजः विश्वयोनिरमेयात्मा तेजोनिधिरनामयः परमेष्ठी परं ब्रह्म वेदगर्भो विराट्सुतः पुलिन्दकन्याभर्ता च महासारस्वतावृतः अश्रितोऽखिलदाता च चोरघ्नो रोगनाशनः अनन्तमूर्तिरानन्दशिखण्डीकृतकेतनः डम्भः परमडम्भश्च महाडम्भो वृषाकपिः कारणोपात्तदेहश्च कारणातीतविग्रहः अनीश्वरो मृतः प्राणः प्राणायामपरायणः विरुद्धहन्ता वीरघ्नो रक्तश्यामगलोऽपि च सुब्रह्मण्यो गुहः प्रीतो ब्रह्मण्यो ब्राह्मणप्रियः वंशवृद्धिकरो वेदो वेद्यो क्षयफलप्रदः इति श्रीसुब्रह्मण्याष्टोत्तरशतनामस्तोत्रम्।